शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्यामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा खदमकृतपुण्यः प्रभवति। तनीयां सुंपांसं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलं वात्तेनं सौरिः कदमपि सहस्रेण शिरसां हरः संक्षुद्धीनं भजति भसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहरदीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझुरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणा स्वमेका नैवासि प्रकटितवराभीत्यभिनया भयात्रातुं धातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणा एव निपुणौ। हरिस्वामाराध्या प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयते स्वरूपित्वां नत्वा रतिनयनलेयेन वपुषा मुनीनामप्यन्तः प्रभवति मोहाय महताम्। धनुपुष्पमौर्वी मधुकरमयी पञ्चविशिखः वसन्तः सामन्तो मलयमरुदायो धनरदः तदाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गत्ते लब्ध्वा जगदिदमनङ्गो विजयते। कोणत्काञ्चीदाम करिकलभकुम्भस्तननता परीक्षेणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणुमपि ददाना करतलैः पुरस्तादास्तानः पुरमदितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपेनीं पोपवनवती चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्यः कतिचन चिदानन्दलहरीम्। मयि मूलाधारे कमपि मणिपुरे हतवहं स्थितं स्वाधिष्ठाने हृदि मरुतकम् आकाशमुपरि मनोपिभ्रूमध्ये सकलमपि भित्त्वा कुलपदं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैश्चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमुद्दुष्टवलयं स्वमात्मानं कृत्वा स्वपिसि कुलकुण्डे विहरिणी। चतुर्दिः श्रीकण्ठैः शिवयोतभिः पञ्चभिरपि प्रभिन्नाभिशम्भोर्नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशाद्वसुदलकलाश्रत्रिवलयां त्रिरेखाभिः सार्धं तव शरणकोणः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौस्तुख्यादा मरललनयान्ति मनसा तपोभिर्दृष्टपामपि गिरिशसायुज्य पदवीम्।